श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने श्रीरामनामवरानन ओं नमेति श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने श्रीरामनामवरानन ओं नमेति श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने श्रीरामनामवरानन ओं नमेति श्रीरामपट्टाभिषेक सर्गम युद्धकाण्डं 131வது सर्गम शिरस्यञ्जलि मादाय कैयेयानन्दवर्धनः पभाषे भरतो ज्येष्ठं रामं सत्यपराक्रमं भूजिता मामिका मादा तत्तं राज्यमिदं मम तत्तदामि पुनस्तुभ्यं यदा द्वमददा मम तुरमेकाकिनान्यस्तां रुषभेन पलीयसा किशोरीव गुरुं पारं नवोडु महमुत्सहे वारिवेहेन महदा विन्नः सेदूरिव शरन् दुर्यबन्ध नमिदं मन्ये राज्यचित्रमसंवृतं कदिं कर इवास्वस्य हंसस्येव च वायसः नान्वेदो मुत्सहे राम दव मार्गमरित्तम यदाचारोऽभिदो वृक्षो जातः सान्तर्निवेशने महांश सुधरारोहो महास्कन्द प्रसागवान् सीर्येद पुष्पितो भूत्वा न बलानि प्रदर्शयन् दस्य नानो भवेतर्थं यस्य हेदोः सरोप्यते येषोपमा महाबाहो त्वमर्थं वेन्दुमर्हसि यस्मान् मनुजेन्द्रध्वं भग्नान् प्रत्यान्न साधिः जह तत्याभिषिक्तं द्वा मनुपश्यतु सर्वतः प्रदबन्धमिवादित्यं मध्याह्ने दीप्ततेजसं दुर्यसंघातनिर्घोषैः काञ्चीनुपूरनिस्वनैः मधुरैर्गीतशब्दैश्च प्रदीभूत्य स्वराघव यावदावर्तते शक्रं यावती च वसुन्धरा दावन्द्वमिह सर्वस्य स्वामित्वमनुवर्धय भरतस्य वशः श्रुत्वा रामः परपुरञ्जयः तदेति प्रतिजग्राह निशसाद सने सुबे ततः शत्रुघ्नवसनान् निपुणाः श्मश्रुवर्तकाः सुगहस्ताः सुगीराश्च राघवं पर्युपासत पूर्वं तु भरते स्नाने लक्ष्मणे चे महाबले सुग्रीवे वानरेन्द्रेश राक्षसेन्द्रे विभीषणे विशोदी दजडः स्नादश्चित्रमाल्यानुलेपनः महार्ह वसनो रामस्तौ तत्र श्रियाज्वलने प्रदीकर्मश रामस्य कारयामास वीर्यवान् लक्ष्मणस्य च लक्ष्मीवा निष्वाहु कुलवर्धनः प्रदीकर्मश सीतायाः सर्वा दशरथस्पुत्र्यः आत्मनैव तदा शक्रुर्मनस्विन्यो मनोहरं ततो वानरपत्नीनां सर्वासामेव शोभनं सगार यत्नात् कौसल्या प्रहृष्टा पुत्रलालसा ततः शत्रुघ्नवशनाद् सुमत्रो नाम सारथीः योजयित्वा स्पिशक्राम रथं सर्वाङ्गशोभनम् अर्घमण्डलसंहासं दिव्यं दृष्ट्वा रणोत्तमम् आरुरोह महाबाहु रामः सत्यपराक्रमः सुग्रीवो हनुमांश्चैव महेन्द्र शत्रुसद्युधि स्नादौ दिव्यनिभैर्वस्त्रैर्जग्मधुः शुभकुण्डलौ वराभरणसम्पन्नां युत्साः शुभकुण्डलाः सुग्रीव बध्यः सीता शदृष्टुं नगरमुत्सुकाः अयोध्यायां तु सशिवा राज्ञो दशरथस्य ये पुरोहितं पुरस्कृत्य मन्त्रयामासूरर्थवत् अशोका विजयश्चैव सुमत्रश्चैव सङ्गताः मद्रयन् रामवृद्ध्यर्थं रुद्ध्यर्थं नगरस्य च सर्वमेवाभिषेकार्थं जयार्हस्य महात्मनः कर्तुमर्हत रामस्य यत्यन्मङ्गलपूर्वकम् इति ते मन्त्रिणः सर्वे सन्दिश्यतु पुरोहितं नगरान् निर्ययुस्दूर्णं रामदर्शनबुद्धयः हरियुक्तं सहस्राक्षो रथमित्र इवानकः प्रययौ
रथमास्ताय रामो नगरमुत्तमं जक्राह भरदोरस्मिन् शत्रुघ्नश्छत्रमादते लक्ष्मणो व्यजनं दस्य मूर्ति संवर्य विजयत् स्वेदं च वालव्यजनं जक्राह पुरदः स्थितः अबरं चन्द्रसङ्गासं राक्षसेन्द्रो विभीषणः ऋषसङ्गैस्तदास्कासे देवैश्च समरुद्गणैः स्तूयमानस्य रामस्य शुश्रुवे मधुरध्वनिः ततः शत्रुजयं नाम कुञ्जरं पर्वतोपमम् आरुरोह महादेजाः सुग्रीवः प्लवकर्षभः नवनाः सहस्राणि ययुरास्ताय वानराः मानुषं विग्रहं कृत्वा सर्वाभरणभूषिताः सङ्ग सप्त प्रणादैश्च दुन्दुभीनां च निस्वनैः प्रययौ पुरुषव्याक्रस्दाम्पुरीं हर्म्यमालिनीं तत्रुस्ते समायान्तं राघवं सबुरहत्सरं विराजमानं वपुषा रथेनादीरतं तथा देवर्तयित्वा काङ्गूत्सं रामेण प्रतिनन्दिताः अनुजग्मुर्महात्मानं प्रातृभिः परिवारितम् अमाद्यैर्ब्राह्मणैश्चैव तदा प्रकृतिर्विवृतः श्रिया विरुरुषे रामो नक्षत्रैरिव चन्द्रमाः स पुरोगामिभिस्दूर्यैस्तालस्वस्तिगवाणिभिः प्रव्याहरद्भिर्मुदितैर्मङ्गलानि ययौ वृतः अशतं जातरूपं च कालः कन्यास्तदा द्विजाः नरामोदकहस्ताश्च रामस्य पुरदो ययुः सख्यं च रामः सुग्रीवे प्रभावं सानिलात्मजे वानराणां च तत्कर्म राक्षसानां च तद्बलं विभीषणस्य संयोग माचच्छेषमन्त्रिणां श्रुत्वादु विस्मयं जग्मु रयोत्यापुरवासिनः दुधीमां नेददाज्ञाय रामो वानरसंवृतः हृष्टपुष्टजनहीर्णां मयोत्यां प्रविवेशः ततो ह्यप्युश्रयन् बौराः पदाकास्ते ग्रहोद्गृहे ऐश्वागाद्युषितं रम्य माससाद पिनुर्गृहम् अदाब्रवीत् राजसुतो भरतं धर्मिणां वरम् अर्थो बहिदया वाशा मधुरं रघुनन्दनः पितुर्भवनमासाद्य प्रविश्य च महात्मनः कौसल्यां च सुमित्रां च कैयेयीमविवाद्य च यश्चत्मद्भवनं श्रेष्ठं सासोगवनिगं महद् मुक्ता वैडूर्यसम्पूर्णं सुग्रीवाय निवेदय तस्य तद्वचनं श्रुत्वा भरतः सत्यविग्रमः बाणौ गृहीत्वा सुग्रीवं प्रविवेश तमालयम् ततस्तैग प्रदीमांश्च पर्यङ्गास्तरणानि च गृहीत्वा विविशुः क्षिप्रं शत्रुघ्नेन प्रचोदिताः उवाच च महादेजाः सुग्रीवं राघवानुजः अभिषेकाय रामस्य तूदानाज्ञापय प्रभो सौवर्णान् वानरेन्द्राणां चतुर्णां चतुरोकडान् ततौ क्षिप्रं स सुग्रीवः सर्वरत्नविभूषितान् यदा प्रत्यूष समये चतुर्णां सागरां वसां पूर्णैर्कटैः प्रीतिशध्वं तदा गुरुदवानराः एवमुक्ता महात्मानो वानरा वारणोपमाः उद्भेदोर्गगनं शीघ्रं गरुडा इव शीघ्रगाः जाम्बवांश हनुमांश वेगदर्शीश वानरः ऋषभश्चैव कलसान् जलपूर्णा नदादयन् नदीसदानां पञ्जानां जलं कुम्भेषु साहरन् पूर्वान् समुद्रान् कलसं जलपूर्ण मदानयद् सुषेणः सद्वसम्पन्नः सर्वरत्नविभूषितं ऋषभो दशिनास्दूर्णं समुद्राज्जलमाहरद् रक्तचन्दनशाखाभिः संवृतं काञ्चनं कडं कवयः पश्चिमाद्दोय माजहार महार्णवाद् रत्नकुम्भेन महना
सीदं मारुतविक्रमः उत्तराञ्च जलं शीघ्रं गरुडानिलविक्रमः आजहारस धर्मात्मा नलः सर्वगुणान्वितः तदैर्वानरैश्रेष्ठै रानीदं प्रेष्यत जलम् अभिषेकाय रामस्य शत्रुघ्नः सचिवैः सह पुरोहिताय श्रेष्ठाय सुहृद्भ्यश्च न्यवेदयत् तदगस प्रयदो वृद्धो वसिष्ठो ब्राह्मणैः सह रामं रत्नमये पीडे सगसीदं न्यवेशयत् वसिष्ठो वामदेवश्च जाबालिरदकाश्यपः गात्यायनः सुयज्ञश्च गौतमो विजयस्तथा अप्यषिञ्जन्नरव्याक्रं प्रसन्नेन सुगन्धिना सलीलेन सहस्राक्षं वसवो वासवं यथा ऋद्विग्भिर्ब्राह्मणैः पूर्वं कन्याभिर्मन्त्रितिस्तथा योदैशैव्याप्यषिञ्चंस्ते सम्प्रहृष्टासनैकमैः सर्वौषधिरैर्दिव्यैर्दैवदैर्नभजी सन्दिदैः चतुर्भिर्लोकपालैश्च सर्वैर्देवैश्च सङ्गदैः ब्राह्मणाः निर्मितं पूर्वं किरीटं रत्नशोभितम् अभिषिक्तः पुरा येन मनुर्वैवस्वतः पुरा दस्यान् ववाये राजानः क्रमाद्येनाभिषेचिताः सभायां हेमक्लुप्तायां शोभितायां महाजनैः रत्नैर्नानाविधश्चैव चित्रितायां सुशोभनैः नानारत्नमये पीडे कल्पयित्वा यथाविधि किरीटेन ततः पश्चात् वसिष्ठेन महात्मना ऋत्विग्भिर्भूषणैश्चैव समयोष्यत राघवः छत्रं दुदस्य चक्राः शत्रुघ्नः पाण्डुरं शुभम् स्वेदं च बालव्यजनं सुग्रीवो वानरेश्वरः अबरं चन्द्रसंहासं राक्षसेन्द्रो विभीषणः मालां ज्वलन्तीं वपुषा काञ्चनीं शतपुष्करां राघवाय ततौ वायुर्वासवेन प्रचोदितः सर्वरत्नसमायुक्तं मणिरत्नविभूषितं मुक्ताहारं नरेन्द्राय ततौ शक्रप्रचोदितः प्रजहुर्देवगन्धर्वा ननृतुस्साप्सरोगणाः अभिषेके तदर्हस्य तदा रामस्य धीमतः भूमिः सस्यवती सैव बलवद्दाश्च पादपाः कन्दवञ्ची च पुष्पाणि बभूवु राघवोत्सवे सहस्रशतमस्वानां देदूनां च हवां तथा तदौ शतं वृषान् पूर्वं विजेप्यो मनुजर्षभः त्रिंशत्कोटिर्हिरण्यस्य ब्राह्मणेभ्यो ततौ पुनः नानाभरणवस्त्राणि महार्हाणि च राघवः अर्घरश्मि प्रदिहासं काञ्चनीं मणिविग्रहां सुग्रीवाय स्रजं दिव्यां प्रायश्चन्मनुजर्षभः वैडूर्यमणिचित्रे च वज्ररत्नविभूषिते बालिपुत्राय धृतीमां नङ्गनायङ्गदे ततौ मणिप्रवरजुष्टं च मुक्ताहारमनुत्तमं सीतायै प्रददौ रामश्चन्द्ररश्मि समप्रभम् अरजे वाससी दिव्ये शुभान्याभरणानि च अवेशमाणा वैदेही प्रददौ वायुसुनवे अवमुख्यात् मनः कण्डान् हारं जनकनन्दिनी अवैशत हरीन् सर्वान् भर्दारांश मुहुर्मुहुः दामिगिदङ्ग्यः सम्प्रेष्य पभाषे जनहात्मजां प्रदेहि सुबहे हारं यस्य दुष्टासि भामिनी पौरुषं विक्रमो बुद्धिर्यस्मिन्नेतानि सर्वसः तदौ सा वायुपुत्राय दं हारमसिदेक्षणा हनुमांस्देनहारेण सुसुभे वानरर्षभः चन्द्रसूर्यां शूषय कौरेण स्वेदाप्रेण यदाशलः ततो द्विविधमैन्दाभ्यां नीलाय च परन्तपः सर्वान् कामगुणान् वीक्ष्य प्रददौ वसुधाधिपः सर्ववानरवृद्धाश्च येषान्य वानरेश्वराः वासोभिर्भूषणैश्चैव यदार्हं प्रतिपूजिताः
विभीषणास्त सुग्रीवो हनुमान् जाम्बवांस्तदा सर्ववानरमुख्याश्च रामेणाक्लिष्टकर्मणः यदार्हं पूजिताः सर्वैः कामैरत्नैश्च पुष्कलैः प्रकृष्टमनसः सर्वे जग्मुरेव यथा कथं नत्वा सर्वे महात्मानं तदस्ते प्लवकर्षपाः विसृष्टाः पार्थिवेन्द्रेण किष्किन्धामप्युपागमने सुग्रीवो वानरश्रेष्ठो दृष्ट्वा रामाभिषेचनं पूजितश्चैव रामेण किष्किन्धां प्राविशद्भुरीं रामेण सर्वकामैश्च यदार्हं प्रतिपूजितः लब्ध्वा कुलधनं राजा लङ्कां प्रायाद्विभीषणः स्वराज्यमखिलं शासने निहदारिर्महायसाः राघव परमोदारः ससास परया मुदा उवाच लक्ष्मणं रामो धर्मज्ञं धर्मवत्सलः आदिष्टधर्मज्ञमह्यो स हेमां कां पूर्वराजात्युषिदां बलेन दुल्यं मया त्वं पितृभिर्धृदाय दां यौवराज्ये तुरमुद्वहस्व सर्वात्मना पर्यनुनीयमानो यदा न सौमित्रीरुवैदि योगं नियुज्यमानोऽस्मि च यौवराज्ये तदास्प्यशिञ्चित् भरतं महात्मा पौण्डरीकास्वमेधाप्यं वाजपेयेन सांस्कृत अन्यैश्च विविधैर्यज्ञै रचयत् पार्थिवर्षभः राज्यं दशसहस्राणि प्राप्य वर्षाणि राघवः सदा स्वमेधानाजह्रे सदस्वान् भूरिदक्षितान् आजानुलम्बबाहुंस महास्कन्दः प्रतापवान् लक्ष्मणानुचरो रामः पृथ्वीमन्वबालयत् राघवश्चाभिधर्मात्मा प्राप्य राज्यमनुत्तमम् ईजे बहुविधैर्यज्ञैः ससुकृज्जादिबान्धवः न पर्यदेवन् विधवान् व्याक्लृतं वयं न व्याधिजं वयं वावि रामे राज्यं प्रशासति निर्दस्यो रभवल्लोका नानर्दः कञ्जीदस्पृशन् न स्म वृद्धो बालानां प्रेतकार्याणि कुर्वते सर्वं मुदितमेषासीत् सर्वो धर्मपरो भवत् राममेवादु पश्यन्तो नाप्स्य हिंसत् परस्परम् आसन् वर्षसहस्राणि तदा पुत्रसहस्रिणः निरामया विशोकाश्च रामे राज्यं प्रशासति रामो रामो राम इति प्रजानामभवन् कथाः रामभूतं जगद्भूत् रामे राज्यं प्रशासति नित्यपुष्पा नित्यबलास्त्रवः स्कन्द विस्तृताः काले वर्षीश पर्जन्यः सुगस्पर्यश्च मारुतः ब्राह्मणाः क्षत्रिया वैश्याः शूद्रा लोभविवर्जिताः स्वकर्मसु प्रवर्तते दुष्टाः स्वैरेव कर्मभिः आसन् प्रजाधर्मधरा रामे शासति नानृताः सर्वे लक्षणसम्पन्नाः सर्वे धर्मपरायणाः दशवर्षसहस्राणि दशवर्षशतानि च भ्रातृभिः सहितः श्रीमान् रामो राज्यमकारयत् दत्यं यहस्य मायुष्यं राज्ञां च विजयावहम् आदिकाव्यमिदं द्वार्षं पुरा वाल्मीकिना कृतं यः पठे शृणुयाल्योगे नरः पापात् विमुच्यते पुत्रकामस्तु पुत्रान् वै धनकामो धनानि च लभते मनुजो लोके श्रुत्वा रामाभिषेचनं महिं विजयते राजा रिपुंशाप्यधितिष्ठति राघवेन यथा माता सुमित्रा लक्ष्मणेन च भरतेनेव कैकेयी जीवपुत्रास्तदा स्त्रियः भविष्यन्ति सदानन्दाः पुत्रपौत्रसमन्विताः श्रुत्वा रामायणमिदं दीर्घमायुष्य विन्दति रामस्य विजयं शैव सर्वमक्लिष्टकर्मणः शृणोति य इदं काव्य
माशं वाल्मीकिना कृतम् श्रद्धदानो जिदक्रोधो दुर्गान् यदि त्रदयसौ समागमं प्रवासान्ते सपदे सापि बान्धवैः पार्थिदांश वरान् सर्वान् प्राप्नुयादिह राघवाद् श्रवणेन सुराः सर्वे प्रीयन्ते सप्रुशृण्वतां विनायकाश्च साम्यन्ति गृहे तिष्ठन्ति यस्य वै विजयेद महिं राजा प्रवासी स्वस्तिमान् व्रजेत् श्रियो रजस्वलाः श्रुत्वा पुत्रान् सुयूरनुत्तमान् भोजयंश्च पडेंश्येम मिदिहासं पुरातनं सर्वपापान् प्रमुच्येद दीर्घमायुरवाप्नुयात् प्रणम्य शिरसा नित्यं श्रोतव्यं क्षत्रियैर्द्विजात् ऐश्वर्यं पुत्रलाभञ्च भविष्यतीत न संशयः रामायणमिदं कृत्स्नं शृण्वदः पठदः सदा प्रीयते सततं नामः स हि विष्णुः सनातनः आदिदेवो महाबाहुर्हरिर्नारायणः प्रभुः साक्षात् रामो रहिश्रेष्ठः शेषा लक्ष्मण उच्यते कुटुम्बवृद्धिं धनधान्यवृद्धिं श्रियश्च मुख्याः सुखमुत्तमंश श्रुत्वा शुभं काव्यमिदं महार्तं प्राप्नोति सर्वां पुविसार्थसिद्धिम् आयुष्यमारोग्यहरं यशस्यं सौप्रातृकं बुद्धिहरं सुखं च श्रोतव्यमेतन्नियमेन सद्भिः रात्यानमोजस्करस्मृतिकामैः एवमेतत्पुरा वृद्धमाख्यानं पत्रमस्तु वः प्रव्याहरद विस्रप्तं बलं विष्णोः प्रवर्ततां देवाश्च सर्वे दुष्यन्ति ग्रहणात् श्रवणात् तदा रामायणस्य श्रवणात् दुष्यन्ति पितरस्तथा भक्त्या रामस्य ये क्षेमां संहितं ऋषिणा कृतां मेघयन्तीह च नरास्तेषां वासस्त्रिविष्टपे इत्याश्रे श्रीमद्वाल्मीकिये आदिकाव्ये युद्धकाण्डे एकदृंसदुद्धरः शततमः सर्गः श्रीरामभट्टाभिषेकसर्गं शम्भूरणं श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने श्रीरामनामवरानन ओं नमः इति श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने श्रीरामनामवरानन ओं नमः इति श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने श्रीरामनामवरानन ओं नमः इति अंजना गर्भशम्भूतं कुमारं ब्रह्मचारिणं दुष्टग्रह विनाशाय हनुमन्तमुपास्महे अंजना गर्भशम्भूतं कुमारं ब्रह्मचारिणं दुष्टग्रह विनाशाय हनुमन्तमुपास्महे अंजना गर्भशम्भूतं कुमारं ब्रह्मचारिणं दुष्टग्रह विनाशाय हनुमन्तमुपास्महे बुद्धिर्बलं यशो धैर्यं निर्भयत्वम् अरोगता अजाक्ट्यं वाक्मृत्युं च हनुमस्मरणात् भवेत् बुद्धिर्बलं यशो धैर्यं निर्भयत्वम् अरोगता अजाक्ट्यं वाक्मृत्युं च हनुमस्मरणात् भवेत् बुद्धिर्बलं यशो धैर्यं निर्भयत्वम् अरोगता अजाक्ट्यं वाक्मृत्युं च हनुमस्मरणात् भवेत् ओम तत्सत्।